పెట్టినారు ఇక్కడ అప్పుడప్పుడు జూమ్ ఇది ఒక వైరు ఏంటి ఇలా పెట్టాలా సెట్ చూడు ఏకాదశరుద్ర దేవతాభ్యో నమో నమః आभ्यं कूष्माण्डं शुभदास्तु मे कूष्माण्डदेव्यै नमो नमः आवाहयामि आसनं समर्पयामि स्कन्दमाता देव्यै नमो नमः सिंहासनगता नित्यं पद्माश्रितकरध्वजा शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी स्कन्दमाता देव्यै नमो नमः आवाहयामि आसनं समर्पयामि कात्यायनी देव्यै नमो नमः चन्द्रहसोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी चात्यायनी देव्यै नमो नमः आवाहयामि आसनं समर्पयामि कालरात्रि देव्यै नमो नमः एकवेणी जपकर्णपूरा नग्नकरस्थिता लम्भोष्टिकर्णिका कर्णी तैलभ्याक्तशरीरिणी वामपादोल्लसोल्लहलताकान्तकभूषण वर्धनमूर्ध्वजा कृष्णा कालरात्रिभयङ्करी कालरात्रिदेव्यै नमो नमः आवाहयामि आसनं समर्पयामि महागौरी देव्यै नमो नमः श्वेतवृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव आवाहयामि आसनं समर्पयामि सिद्धिदात्री देव्यै नमो नमः सिद्धगन्धर्वयक्षाद्यैरसुरैरमरैरपि सेव्यमाना सदा भूति सिद्धिदा सिद्धिदायिनी सिद्धिमाता देव्यै नमो नमः आवाहयामि आसनं समर्पयामि नवदुर्गी देव्यै नमो नमः श्रीसूक्तेन दुर्गासूक्तेन षोडशोपचार पूजान् समर्पयामि అందరికి కూడా బొట్లు పెట్టేసి పెట్టేసి మళ్ళీ తూర్చేసుకున్నాం కలర్ అవుతుందా అయితే వద్దులే వేసేసి చీరల పైన వేసేసి ఏకం శరణమహం ప్రపద్యే సుతరసితరసే నమః अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गानि विश्वाः प्रोश्च पृथ्वी बहुला न पूर्वे भवातो कार्यतनयाय संयोः विश्वानि न दुर्गः जातवेधः सिन्धुन्ननावातुरितातिपर्षीम् अत्रिवन्मनसा ज्ञानोऽस्माकं बोध्यविता तनूनाम् पृतनाचितकुं सहमानमुग्रमग्निकुं हुवेम परमात्सदस्तात् सनक्पर्षदति दुर्गानि विश्वाग्नावेव क्षामध्येवो अतिदुरितात्यग्निः प्रत्नोषिकमेढ्यो अध्वरेषु सनाश्च होता नव्यश्च सत्सीं स्वाञ्चाग्ने तनुवं दिप्रयस्वास्मभ्यं च सौभगमायजुष्व गोभिर्जुष्टमयिजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकैहमादयन्त कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ यशुचिक् प्रयतो भूत्वा जुहुयादाज्यमन्वः
श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् आनन्दः कर्धमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मासने पद्मपूरो पद्माक्षी पद्मसंभवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै च गोदायै वनदायै महादने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तैश्वाजाभिघोरतम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः बृहस्पतिर्वरुणं धनमश्नुते वैनते यशोमं पिब सोमं कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीज नवब्रह्म पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायदाक्षीं विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं नयि सन्निधत्स्व या सा पद्मासनस्था विपुलकथितये पद्मपत्रायुताक्षीं गम्भीरा वर्तनाभिस्तनवर्णमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्गणगणखचितैश्चापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सर्वदेवताभ्यो नमो नमः आवाहितमण्डपदेवताभ्यो नमो नमः नानाविध परिमलपत्रपुष्पार्चितान् समर्पयामि धूयधूमाघ्रापयामि दिवं दर्शयामि धूपदीपानानन्तरं शुद्धाचमनीयं समर्पयामि नमस्कारान् समर्पयामि नमस्करोमि। नवदुर्गादेव्यै नमो नमः। తాంబూలం ప్లేట్ పెట్టేసి పెద్ద తాంబూలం తీసుకో నవదుర్గ తాంబూలం ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి यो यो न प्रचोदयात् सत्यन्वर्तेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि नारीकेल कदलीफल खर्जूलफल महानैवेद्यं निवेदयामि काश्मीरफल महानैवेद्यं निवेदयामि ओं प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा सबानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि हस्तोपाद प्रक्षाल्यानन्तरं शुद्धाचमनीयं समर्पयामि मङ्गलनीराजनम् ओम मधो पूर्णं दधाति मधव्यसानीति एकदा ब्रह्मण उपहरति एकदैव यजमानायुस्तेजो दधाति साम्राज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यं रघुरं करुणावतारं संसारसारं भुजगेन्द्रहारं हृदयारविन्दे भवं भवानी सहितं एकादश रुद्रदेवताभ्यो नमो नमः नवदुर्गादेवताभ्यो नमो नमः भ्रमराम्बा समेत मल्लिकार्जुन महास्वामिने नमो नमः
मंगल नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि बोलो जगदम्बे माता की भ्रमराम्बा मल्लिकार्जुन भगवान की हिमालय गुरुदेव भगवान की भारत माता की गो माता की ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि गणाम्बिकाय विद्महे महातपायै धीमहि ओम सहस्रपरमा देवी शतमूला शतांकुरा सर्वगं हरतु मे पापं दुर्वादस्वप्ननाशन ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर् शिवो मे अस्तु सदा शिवो यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पापोऽहं पापकर्माणा पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत् अन्यथा शरणं नास्ति त्वमेव शरणं तस्मात् कारुण्यभावेन रक्ष रक्षो रक्ष रक्षो रक्ष रक्ष परमेश्वरी ఇంకా పూలు ఇచ్చేసి పార్వతుల దగ్గరికి వచ్చేసి బ్రహ్మ కూడా వేసేసి ఉవ్వ కొడినా ఉవ్వ नवदुर्गे देव्यै नमो नमः भ्रमराम्बा समेत मल्लिकार्जुन महास्वामिने नमो नमः तव पादारविन्दयोः सुवर्ण दिव्य मंत्र पुष्पांजलिं समर्पयामि प्रदक्षिणपूर्वक नमस्कारान् समर्पयामि नमस्करोमि श्रीदेव्यै नमो नमः महादेव्यै नमो नमः महाकाली देव्यै नमो नमः महालक्ष्मी देव्यै नमो नमः महासरस्वती देव्यै नमो नमः महागौरी देव्यै नमो नमः नवदुर्गा देव्यै नमो नमः नानाविध परिमलपत्र पुष्पार्चितान् समर्पयामि नमस्कारान् समर्पयामि नमस्करोमि सर्वलोक कल्याणार्थं यजमानस्य मनः संकल्पित सकल कार्य दिग्विजयता फल सिद्ध्यर्थेन यस्य स्मृत्या जनामोक्तितमः पूजा क्रियादिशो नून्यं सम्पूर्णतां याति सद्यो वन्दे परमेश्वर परमेश्वरी मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी पूजं मया देवी परिपूर्णं तदस्ते अनया पूजया भगवतौ सर्वात्मकौ सर्वं श्री गुरुदेवतार्पणमस्तु भ्रमराम्बा समेत मल्लिकार्जुन महास्वामी देवतार्पणमस्तु यो वेदां ब्रह्मणो वेदा अमृतेनामृताम्बुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः यजमानस्य राजमुखे राजद्वारे राजकीये सर्वदा दिग्विजयता फलसिद्धिरस्तु मनः संकल्पित सकल कार्य दिग्विजयता फलसिद्धिरस्तु सर्वदेवता सेवा फल प्राप्तिरस्तु गुरुदेवता सेवा फल प्राप्तिरस्तु हिमालय गुरुदेवता यागंटीश्वर स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्षता फल सिद्धिरस्तु सर्वदेवता अनुग्रहता सिद्धिरस्तु मनः संकल्पित सकल कार्य दिग्विजयता सिद्धिरस्तु शुभं भवतु पार्वती पतये शिव हर हर महादेव पार्वती भ्रमराम्बा समेत मल्लिकार्जुन महास्वामी की जय भुवनेश्वरी माता की जय माता की जय भारत माता की भारत माता की शिव सांब जय नमः पार्वती पतये शिव हर हर महादेव शुभम ससरागढ़ श्री चक्रम కూడా ఊవతమ్మ पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्थे नमः आदित्यवर्णे तपसोदि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपकानि दन्तमायान्तरायाश्च भाग्य अलक्ष्मी सर्वमङ्गल माङ्गल्ये सक्तमे बदना पुनन्ता यत्रधेरा मनसा वाचमक्रद अष्टादधाय सख्यानि जानते भद्रेशां लक्ष्मीर्निहितो दिव प्रणादेवी सरस्वती वाचे विर्वाचिनीवती दीनामवित्रियवत् गौरीमिमाय सलिलानि तक्षत्येकपदे त्रिपदे सा चतुष्पदे अष्टापदे नवपदे बभूवशी सहस्राक्षरा परमे व्योमन् श्रीचक्रदेवताभ्यो नमो नमः
भुवनेश्वरी देव्यै नमो नमः मूलस्थानेन भुवनेश्वरी देव्यै नमो नमः नमस्कारान् करोमि ह्रीङ्कारासनगर्भितां नरसिकां सौक्लीं कलाविभ्रतीं सौवर्णां वरधारणीं वरदां धौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकभाषमङ्कुशधरां सद्भूषितामुज्ज्वलां वाङ्गौरीं त्रिपुरां वरात्परकरं श्रीचक्रसञ्चारिणीं श्रीचक्रदेव्यै नमो नमः ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं सत्येन वरिष्ठामि अमृतमस्तः ब्रह्मणेश्वरः मध्ये पानीयं समर्पयामि हस्तोपादप्रक्षालयामि शुद्धाचमनीयं समर्पयामि नमस्कारान् करोमि ओम अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्रीचक्रस्थापन श्रीचक्रदेव्यै नमो नमः मङ्गलनीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्कारान् समर्पयामि नमस्करोमि हर नमः पार्वतीपतये शिव हर हर महादेव हर शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी सप्तसन्ना मम सर्वदा पाशमभेदमुद्रां दैवहन्तीं यत्र धीरा मनसा वाचमक्रदा अत्र सखाय सख्यानि जानते भद्रैषां लक्ष्मीर्निहितौ दिवा प्रणो देवी सरस्वतीगाय विद्महे महातपायै धीमहि तन्नो गौरी प्रचोदयात् महागौरी देव्यै नमो नमः महाकाली महासरस्वती महागौरी देव्यै नमो नमः तव पादारविन्दयोः सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणपूर्वक नमस्कारान् समर्पयामि नमस्करोमि सुस्मृत्या चरामोक्तदपूजा क्रियादिशं नून्यं सम्पूर्णतां याति सद्यो वन्दे परमेश्वरी मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी पूजितं मया देवी परिपूर्णं तदस्तु मे अनया पूजया भगवतो सर्वात्मको सर्वं श्रीचक्रदेवता शतं जीवं शरदो वर्तमान इत्यपि निगमो भवति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः చాలు ఇక్కడ మైక్ సార్ మైక్ ఇచ్చి నాకేం ఆడబడింది ఎప్పుడు పడింది ఆయన అది కడతాను చూసాం కదా ఫ్రైడేనా सर्वतत्त्वात्मिकायै श्री ललिता त्रिपुर सुंदरी पराभट्टारिकायै तांबूरान् सर्वोपचारान् परिकल्पयामि देव्यै नमो नमः ओम ऐं ह्रीं श्रीं क्लीं सौः नमस्त्रिपुर सुंदरी उदजदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी
नित्यग्निन्ने भैरुण्डे वह्निवासिनी महावज्रेश्वरी शिवदूते स्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनी चित्रे महानित्ये परमेश्वरी नित्रेशमयी षष्ठीशमयी बुद्धिशमयी चर्यानाथमयी लोपामुद्रमयी अगस्त्यमयी कालातापनमयी धर्माचार्यमयी मुक्तकेशीश्वरमयी दीपकलानाथमयी विष्णुदेवमयी प्रभाकरदेवमयी तेजोदेवमयी मनोजदेवमयी कल्याणदेवमयी वासुदेवमयी रत्नदेवमयी श्रीरामानन्दमयी अणिमा सिद्धे लघिमा सिद्धे महिमा सिद्धे ईशित्व सिद्धे वशित्व सिद्धे प्राकाम्य सिद्धे भक्ति सिद्धे इच्छा सिद्धे प्राप्ति सिद्धे सर्वकाम सिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुंडे महालक्ष्मी सर्वसंशोभिनी सर्वविद्राविणी सर्वाकर्षिणी सर्ववशंकरी सर्वोन्मादिनी सर्वमहांकुशे सर्वखेचरे सर्वबीज संक्षोभिनी गुप्ततरयोगिनी सर्वसंक्षोभिनी सर्वविद्राविणी सर्वाकर्षिणी सर्वाह्लादिनी सर्वसम्मोहिनी सर्वस्तंभिनी सर्वजृंभिनी सर्ववशंकरी सर्वरंजनी सर्वोन्मादिनी सर्वार्थसाधिके सर्वसंपत्तिपूरणी सर्वमंत्रमयी सर्वद्वन्द्वाक्षयंकरी सर्वसौभाग्यदायक चक्रस्वामिनी संप्रदाय योगिनी सर्वसिद्धिप्रदे सर्वसंपत्प्रदे सर्वप्रियंकरी सर्वमंगलकारिणी सर्वकामप्रदे सर्वदुःखविमोचनी सर्वमृत्युप्रशमनी सर्वविघ्ननिवारिणी सर्वांगसुंदरी सर्वसौभाग्यदायिनी सर्वार्थसाधकचक्रस्वामिनी कुलोत्तीर्णयोगिनी सर्वज्ञे सर्वशक्ते सर्वैश्वर्यप्रदायिनी सर्वज्ञानमयी सर्वव्याधिविनाशिनी सर्वाधारस्वरूपे सर्वपापहरे सर्वानन्दमयी सर्वरक्षाकरस्वरूपिणी सर्वेप्सितफलप्रदे सर्वरक्षाकरचक्रस्वामिनी निगर्भयोगिनी वशिनी कामेश्वरी मोदिनी विमले अरुणे जयिनी सर्वेश्वरी कौलिनी सर्वरोगहरचक्रस्वामिनी रहस्ययोगिनी वाणिनी चापिनी पाशिनी अंकुशिनी महाकामेश्वरी महावज्रेश्वरी महाभगमालिनी सर्वसिद्धिप्रदचक्रस्वामिनी अतिरहस्ययोगिनी श्री श्री महाभट्टारिके सर्वानंदमय चक्रस्वामिनी परापर रहस्य योगिनी त्रिपुरे त्रिपुरेशी त्रिपुरसुंदरी त्रिपुरवासिनी त्रिपुराश्री त्रिपुरमालिनी त्रिपुरासिद्धे त्रिपुरांबा महात्रिपुरसुंदरी महामहेश्वरी महामहाराज्ञी महामहाशक्ते महामहागुप्ते महामहाज्ञप्ते महामहानंदे महामहास्कंदे महामहाशये महामहाश्रीचक्रनगर साम्राज्ञी नमस्ते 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 नमः। चक्रदेवताभ्यो नमो नमः सर्वदेवताभ्यो नमो नमः अवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखाम्बुजे आचमनीयं समर्पयामि ऋचकाम्बुजे आचमनीयं समर्पयामि नमस्करोमि अभिवस्त्रा सुवसनार्ष्याभिधेन सदिगा पूयमाणाः विचन्द्रा भरतवेणो हिरण्यान् विश्वाभिरतिनो देवसोमावस्त्रयज्ञं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेन सहजौ पुरस्तात् आयुष्यमग्रौ प्रजमञ्च शुभ्रौ यज्ञोपवीतं प्रणवस्ततेजः यज्ञोपवीतार्थे अक्षरान् समर्पयामि गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां स्वामि होमह्वयेष्यं दिव्यपरिमळगन्धां धारयामि आयिने देवरायिने दोरवारोहन्त पुष्पिणी हरिद्रश्च पुण्डरीकाणि समुद्रस्य गृहायिमे अलङ्करणार्थे आभरणार्थे हरिद्राचूर्णानि समर्पयामि कुङ्कुमं काञ्चनं दिव्यं कामिन्यां कामसम्भवं कुकुमेणार्चितशम्भोदशान्तिं प्रयच्छ मे अलङ्करणार्थे आवरणार्थे हरिद्रा कुङ्कुमचूर्णानि समर्पयामि कैलासवासिनी देवी कस्तूरी तिलकधारिणी कामिनी गिरिजा गौरी कुङ्कुमाणमातृकाशया कुङ्कुमाविलेपनां समर्पयामि योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति
चंद्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुवान् भवति पुष्पैः पूजयामि सुपुष्पैः सुपूजयामि पुष्पं मालिकायां धारयामि धूपं वनस्पत्योरसोपेतो गन्धाढ्यो धूपोत्तमः आग्रे यः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् दिव्यधूपमाग्रापयामि दीपं दर्शयामि दूर्वन्तं दूर्वतं योऽस्मान् दूर्वतं वयं दूर्वामः दिव्यधूपमाग्रापयामि दीपं दर्शयामि दिव्यधूपानान्तरः शुद्ध आचमनीयं समर्पयामि नैवेद्यं षड्रसोपेतो नानाभक्षसमन्वितो हृदि क्षीरकृतोपेतो महाकाली महासरस्वती देवी नमो नमः गंटवी అడిగెట్టారు పట్టుకోమల్లా ओम हिरण्यपात्रं मदो पूर्णं दधाते मदव्योसानीति एकदा ब्रह्मण उपहरते एकदैवैजमानायुक्तेजो दधाते साम्राज्यं भौज्यं साराज्यं वैराज्यं कारणेज्यं राज्यमहाराज्यमादिगत्यं कर्पूरानन्दमङ्गलनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि शिव सांबदे नमः पार्वती पतये शिव हर हर महादेव सर्वभूतेषु विद्यारूपेभ्यां या देवी आचार्येभ्यो नमः गुरुभ्यो नमः आचार्येभ्यो नमः देवताभ्यो नमः गुरुदेवताभ्यो नमः गुरुदेवताभ्यो नमः गुरुपुत्र महेश्वरी అందరూ మనసులో మమ అనుకోండి మమ భారతే పరమేశ్వర మంత్రిస్యాయ భారతే పరమేశ్వర ప్రీత్యర్థం నవదుర్గా దేవతా మంత్రిస్యాయ నవదుర్గా దేవతా ప్రీత్యర్థం అష్టోత్తర సహిత శతకల్ప దేవతా మంత్రిస్యాయ ప్రీత్యర్థం శిరగణానందపస్యావాహి దేవతా ప్రీత్యర్థం శిర సంభారాజ్ఞయ వర్తమానస్యాయ బ్రహ్మణః దివ్యవార్తే వైరస్వరాన్వంతరే కలియుగే जन्मोद्भवे भरतखंडे तुंगभद्रे मध्य प्रदेशे पश्चिम प्रदेशे आंध्र राष्ट्रे रायलसीमा प्रांते
चिन्नते गोरग्रामे मंडपस्य आवाहिता सकल श्री शक्ति देवता सन्निधौ मल्लिकार्जुन महास्वामी देवता सन्निधौ सकल सद्भक्तजनानां सन्निधौ व्यावहारिकचान्द्रमाने शालिवाहनशके प्रभुवादे शिष्टमत्राणां मध्ये स्वस्त्रे रवणां संवत्सरे उत्तरायणे शिशिर ऋतौ माघमासे बहुलपक्षे अद्य चतुर्दशी ऋतौ वासरस्तु वासरः भौमवासरे प्रातःकाले शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषनिष्ठाय अस्यां शुभऋतौ अभिधानस्य क्षेमस्ते मदयत्रैर्य विजय अभयाभिभावकेश्वरावृद्ध्यर्थो धर्मार्थकाममोक्ष चतुर्विधफलपुरुषार्थप्राप्त्यर्थो दैवप्रीत्यर्थो मनोवाञ्छाफलसिद्ध्यर्थो सद्गुरुदेवता संपूर्ण अनुग्रह प्रसिद्ध्यर्थो निरंतर शिवभक्ति शिवचिंतन शिवज्ञान शिवदर्शन सिद्ध्यर्थो लोककल्याणार्थो अद्य करिष्यमाणः एकवारुद्राभिषेक पूजां करिष्ये इति संकल्प्य कुसुमाचार्योद्भोगपात्रे क्षिप्य हस्तमाचार्या ओम कलशस्य मुखे रुद्र कंठे विष्णुसमाश्रितः तत्तस्थितो ब्रह्मा मध्ये मातृणाः सर्वे सप्तत्वे भावसुंदरः जातवेदस्सामवेदः चरणः कलशां कुसुमाश्रितः शान्तिः पुष्टे कले तथा आयां शान्तिः दुर्गक्षेकारकः देवा गोदावरी सरस्वती कावेरीस्मिन् सन्निधिं कुरु कावेरीं जगत्यादि कृष्णवेण्या च गौतमी भागीरथी विख्याता पंचगंगा प्रकीर्तिता ओम आकलशे सुधावति पवित्रे परिचिच्यते यज्ञेशवर्धते सोमलोचनारोहन्न प्राजसेद्यम् आपामा इदगं सर्वं विश्वा వక్రతుండ మహాకాయ సూర్యకోటాలు మహాగణపతి అనుకుంటూ మనసులో ఉచ్చరించండి మహాగణాధిపతయే నమః మహాదేవ హర హర మహాదేవ हर हर महादेव हर हर महादेव शंभो शंकर शंभो शंकर ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवसुतैषवे नमः नमस्ते अस्तुधन्वने भावे यामशंकरशंतहस्ते विवर्षस्तवे शिवांगे प्रदां गुरुमाहिगं से पुरुषं जगत् नवदनात्तागिरिजाख्यामदामसे सर्वमिज्जगत यक्ष्मगं सुमना असदा भ्यामातरुवक्ता प्रथमादेव्याभिषगा हेगुश्च सर्वान् जम्भयं सर्वास्त्रियादुधान्यास्ताङ्ग अर्णवत भद्रस्य मङ्गलः हे देवागं रुद्राभिषादरेण गोपा अदृशक्तदृशक्तदहायः विश्वा भोदानसदृष्टा प्रयाजनः अस्तु नीलक्ष्मीवाय सहस्राक्षाय मीडुषे अस्य सुमना भवान् यस्मनः पक्षिणो विशल्यो बाणवागम् उदरायणस्य विशङ्कते हेतेर्मीढुस्तमहस्ते बभूवते गणः अस्मान् विश्वदस्मा यज्ञः परिभुजास्ते अस्मान् नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो तस्मिन्नराय त्वदेवते पतेनां पतये नमो नमो बुद्धुजाय विद्याधिनेनां पतये नमो हरिकेशायोपधीते पुष्टानां पतये नमो नमो भवस्य हेते जगतां पतये नमो रुद्राय दाविनेक्षे नमो नमो मन्त्रिणे वाजेक्षानां पतये नमो नमो भुवस्वये वायुस्तुताय शरीरां पतये नमो नमो कोशाय गन्धयते पत्नीनां पतये नमो नमः कृष्णवेताय तावदेवतानां पतये नमः नमस्सहमानाय व्याधिनीनां पतये नमो नमः कुकुभाय निषङ्गिने स्तेनानां पतये नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो मञ्चरे परिवञ्चन्यस्थायोनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सुगाविद्रो
श्रीगातुं सत्यमुष्णता पदये नमः
रुद्राय
हर नमः पार्वतीपतये शिव हर हर महादेव बंबोरा शंकर भगवान की ओम ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात सबोऽयं विश्वतो भूत्वा अत्यधिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं यदन्नेनातिरोहते एतावानस्य महिमा अथोऽध्यायागुंश्च पुरुषः अस्य विश्वभूतानि विवादस्यामृतं दिवे विवादोर्ध्व उदयेत्पुरुषः स्येहा भवात् पुनः विश्वं व्यक्रामत शासनानशने अभि तस्माद् विराट जायत अधिपुरुषः जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः पुरुषेण हविषा देवा यज्ञमतन्वत अस्यासेदाज्य सप्तास्यासन् परिदयः सप्तसमिदः कृतः वाजत्यज्ञं तन्वानाः आदश्वा अजायन्त एके च भयादतः गावः जज्ञिरे तस्मात् जात अजावयः यत्परशं यददः तथा व्यकल्पयन् किमस्य कौमाः बाहुरूपादावुच्येते ब्राह्मणास्य मुखमासे बाहुराजन्यः कृतः तदस्य यद्वैश्यः पद्यागुं शूद्र अजायत चन्द्रमा मनसा जातः सूर्य अजायत आदिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत आसेदन्तरिक्षो संवर्तत अभ्यां भूमिर्दशश्रोत्रात् तथा लोकागुम् अकल्पयन् दाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते पुरस्ताद्यमता चक्रः प्रविद्वान् प्रतिशश्चतस्रः विद्वान् अमृत इह भवते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः धर्मान् प्रथमान्यासन् महिमानः सजन्ते यत्र पूर्वे सात्या सन्ति देवाः ह्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधि यत्पष्टा विदधद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवनं तमसः परस्तात् विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते धीराः परिजानन्ति यानि परीचीना पदमिच्छन्ति वेदसः देवेभ्य आतपति देवानां पुरोहितः देवेभ्यः जातः रुचाय ब्राह्मये ब्राह्मण जनयन्तः देवाग्रेदब्रवन् वैवं ब्राह्मणो विद्यात् देवा असन्वशे श्रेष्ठते लक्ष्मीश्च यज्ञपतये स्वस्तिरस्तुनः निर्मानुषेभ्यः चन्नास्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः रुद्राय प्रचेतस मेढष्टमाय तव्यस ोचेमचन्तमगं हृदे न अदितिः करक्तश्वेन्द्रुभ्या यथा गवे यथा तोकाय रुद्रयो न
मित्रवरुणो यथा रुद्रस्तिके तत् यथा विश्वे सजोषसः मेधपतिं मेधपति रुद्रञ्जलाशभेषज तच्छ्यो सुम्नमीमहे शुक्र इव सूर्यो हिरण्यमिव रचत श्रेष्ठो देवानां वसुः नः करत्यर्वते सुगं वेषाय वेश्य ऋभ्यो नारिभ्यो गवे अस्मे सामश्रियमधिनिदेहि तस्य नृण महिश्रवस्तु विनृम्नो सोम परिबाधो मारातया जिघुरन्ता आन इन्द्रो वाजे भज अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजोऽयं शिवाभिमर्शनः अयं मातायं पितायं देवातुरागमता इदं तव प्रसर्पणं शुभं दवेहिनिरे अर्हन् विवर्षसायकान् निधनवारहान् निष्कं यजतो विश्वरूपम् निदं दयसे विष्मभ्वं नवाहोऽसि रुद्रत्वदस्ते तत्परशाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् शृङ्गं वर्णं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं इन्द्रो वर्णो बृहस्पतिः सविता च पुनन्तो पुनः पुनः मित्रान आप औषधयः सन्त दुर्मित्रास्तस्मै भूयास्तर्यास्मान् वेष्ठियं च भजन् विष्णः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्ये नमोऽद्यः यदपां क्रोरा यदमेद्या यदशान्तं तदपगच्छतात् अत्याचनादते पानाध्यच्च उग्रात् प्रतिग्रहात् वरुणो राजा पाणिनाह्यवमर्षद सोऽहम पापो विरजो निर्मुक्तो मुक्तकिल्बिषः नागस्य पृष्ठमारुह्य गच्छेत् ब्रह्मसलाकता इमं मे गङ्गे यमुने सरस्वति शुद्धत्रिस्तो मगुं सजता परिष्टिया अतिज्ञयामरुद्वृधे वितस्तयार्जेकेय शृणुह्या शशमया सत्यं च वेद्धा तपसोऽध्यजायत रात्रिरजा क्षमथा सुवः पृथिव्यागुमजस्वमान्तरिक्षे विरोधसे नागस्तदा पावर्णः पुनस्त्वघमर्षणः एष भूतस्य भौते भुवनस्य पृथिव्योर्हिरण्मयगुं सग्गं श्रितगुं सुवार्द्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जहामि स्वाहा अकार्यकार्यवकीर्णेस्तेनो भ्रूणः गुरुतल्पगः वर्णपामगमर्षणस्तस्मात् पापात्रमच्छत ఇమాగుంస్తదాపో వరుణ పునాత్వగమర్షణః. భక్తులందరూ కూడా ఒక వరుస క్రమంలో ఒక్కొక్కరుగా వచ్చి స్వామివారి పైన పాలు పోయండి. ఒక్కొక్కరుగా ఒక వరుస క్రమంలో ఎడవైపు నుండి వచ్చి పాలు పోసిన తర్వాత కుడివైపు నుండి వెళ్ళండి. भूति
वृद्धिं च सर्वान् निर्णदमेन्द्रः श्रीश्वेतां यशः श्रियं वासय मे कुले मातरं पद्ममालिनी देवीं मातरं श्रियं वासय मे कुले सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वा भिल्लेयं पुरुषानः पंचदशे गावसृजनं लभे पुत्रा स्वयं से देवी देवता ब्रह्मा भजस्वभाग्ये सौख्यं लभाम्यः देवी सर्वकामसिद्धये भवति माता आयुष्मन्तं करोतु चन्द्रसूर्याग्नि सर्वाभां श्री महालक्ष्मी उपास्महे बृहस्पतिर्वर्णं धनमश्नुते धनस्य सोमिनो मह्यं ददातु सोमिने भवद्भिर्भुज्ञानां भक्तानां श्रीसूत्रं जपेत् सदा
धीमहि तन्नो दुर्गः प्रचोदयात् सहस्रपरमा देवी शतमूलशतङ्करा सर्वगुणहरते पापं दूराधुस्वप्तराशिनी देवानो दूर्वे प्रदनसहस्रेण शतेन च स्ते देवेष्टके विदेव हरिया भयसाधायिष्यामि रक्षस्व मां पदे पदे दुर्गता श्रीराहीन दृष्टेन शतबाहुना दृष्टिके ब्रह्मदत्तासिकांशमेनाभिमन्त्रिता सूरेणाय सलिलाय दक्षत्येकपदे विपदे साधुष्पदे धनुर्धरै विद्महे सर्वसिद्ध्यै च धीमहि अन्धारं शत्रूणां कुलिराजन्तोपदिङ्गवा अहमस्मि सपत्नेन्द्र इवारिष्टो अक्षतः अधः सपत्नामे पदरिणे सर्वे अभिजिताः అభిషేకం చేయగలరు రండి, అభిషేకం చేయకుండా ఉన్నారు రండి. కాబట్టి ఇంకా పాల్పోయే వాళ్ళ భక్తాలు ఎవరైనా ఉంటే ముందుకొచ్చి త్వరగా స్వామివారికి పాలు అర్పించాలని కోరుతున్నాము.
सर्वचन्द्रश्च सूर्यश्च सर्वं ब्रह्म प्रजापति वरिष्ठे भवनं वरिष्ठे तेजो वरिष्ठे यशो वरिष्ठे तपो वरिष्ठे ब्रह्म वरिष्ठे सत्य वरिष्ठे अहमेव भस्तरं मे प्रजाये पशूनां भूयात् भस्तरमहं प्रजाये पशूनां भूयात् प्राणापानं पृथिवापानं प्राणापानं मय मेधा मय प्रजा मय यज्ञस्तेजो ददातु मय मेधा मय प्रजा मय इंद्रिय ददातु मय मेधा मय प्रजा मय सूर्य प्रजा ददातु यवे रक्त व्यक्तमान अस्मानष्टे विदष्टिना सौभगे विदे वर्णा विद्रावरहामा मैं पापा की है ना सर पापा की श्री मल्लिकार्जुन स्वामी रुद्राभिषेकोत्सव पंचामृताभिषेकोत्सव फल पंचामृताभिषेकोत्सव रस पंचामृताभिषेकोत्सव नानाविध विविध द्रव्य अभिषेकोत्सव शुद्धोदस्नानं समर्पयामि आपोहिष्ठामयो भवत्ताय ऊर्जेददातः ग्रामश्रीमतमारुस्तस्य भाये देहनः तस्मारङ्गमा भवत्सख्या शुद्धोदस्नानं समर्पयामि हरे नमः शंकर अलंकरण
ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलकलधराय नमः सर्वभूतनाय नमः
पार्वती वरे शिव हर हर महादेव लिंगाष्टकम् ब्रह्ममुरारि सुरार्चितलिंग निर्मलभासित शोभितलिंग शिवाय ओम नमः शिवाय नमः शिवाय ओम सकललिंग रावण धर्म विनाशकलिंग सदा शिवलिंग ओ शंकर नमः शिवाय सांब सदा शिवाय मल्लिकार्जुनाय शिवाय नमः शिवाय ओम नमः शिवाय नमः शिवाय ओम नमः शिवाय नमः शिवाय ओम नमः शिवाय नमः शिवाय कनक महामणिभूषित लिंग बलिपति विस्तृत शोभित लिंग दक्षसुरंग विनाशक लिंग प्रणमामि सदा शिवलिंग ओम नमः शिवाय नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय नमः शिवाय ओम नमः शिवाय नमः शिवाय देवगणार्चित सेवित लिंग भावै भक्ति विलेव लिंग दिनकर कोटि प्रभाकर लिंग प्रणमामि सदा शिवलिंग ओम नमः शिवाय नमः शिवाय ओम नमः शिवाय